इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुवर्या जलसुरक्षायै प्रयत्नानाम् आह्वानम् अकरोत्। षष्ठं राष्ट्रिय जल पुरस्कारं च प्रदत्तवती। महाराष्ट्र प्रथमस्थानं प्राप्नोत्। आन्ध्रप्रदेशे संघट्टे माडवी हिडमा इत्यनया सह 6 माओवादिनः मारिताः। रक्तदुर्ग प्रकरण सन्दर्भे दिल्ल्याम् अल फलाह समूहेन सम्बद्धेषु 25 स्थलेषु प्रवर्तननिदेशालयेन निरीक्षणं विहितम्। भारतं विकसितदेशानाम् आवाहनम् अकरोत् यत् ते जलवायु परिवर्तनमुद्दिश्य आधिक्येन सहयोगं कुर्युरिति। अपि च बहिष्कृतायाः बांग्लादेशस्य प्रधानमन्त्री शेख हसीना इत्यस्याः मृत्युदण्डस्य संयुक्तराष्ट्रसङ्घः विरोधम् अकरोत्। अथ वार्ताः विस्तरेण। अद्यत्वे जलवायु परिवर्तनेन जलचक्रे अपि प्रभावः भवतीति अवधानं कृत्वा राष्ट्रपतिः द्रौपदी मुर्मू इत्येषा जलस्य लभ्यतां सुरक्षां च करणाय सर्वान् मिलित्वा कार्यं कर्तुम् आग्रहम् अकरोत्। नवदेहल्यां षष्ठं राष्ट्रिय जल पुरस्कारं 2024 अथ प्रथमं जल पंचायत जल भागीदारी इति पुरस्कारांच ददन्ती राष्ट्रपतिः अवदत् यत् देशे जलस्य कुशलप्रयोगः आवश्यकः अस्ति, यतोहि जनसंख्यायाः दृष्ट्या जलसम्पदः परिमिताः सन्ति। सा पुरस्कारविजेतृभ्यः जलसंरक्षणार्थं कृतप्रयासानां कृते धन्यवादान् दत्तवती। गतवर्षे प्रारब्धस्य जलसंरक्षण जनसहभागित्व कार्यक्रमान्तर्गतं 3.5 मिलियनाधिकाः भूजल पुनर्भरण संरचनाः निर्मिताः इति राष्ट्रपतिः अवधानं दत्तवती। भूजल के स्तर को बनाए रखना बहुत महत्वपूर्ण है। मुझे ये जानकर प्रसन्नता हुई है कि पिछले वर्ष शुरू किए गए जल संचय जन भागीदारी कार्यक्रम के तहत 34 लाख से अधिक, आज तो 35 लाख बताया गया है, अधिक ग्राउंड वाटर रिचार्ज स्ट्रक्चर्स का निर्माण किया जा चुका है। सर्कुलर वाटर इकोनॉमी की प्रणालियों को अपनाकर सभी इंडस्ट्रीज तथा अन्य स्टेक होल्डर्स जन संसाधन का प्रभावी उपयोग कर सकते हैं। कार्यक्रमेऽस्मिन् सम्बन्धितमन्त्रिणः अपि उपस्थिताः आसन्। माओ विरोधी कार्येषु महत्वपूर्ण विकासरूपेण आन्ध्रप्रदेशस्य अल्लूरी सीतारामराजू मण्डलस्य आन्ध्र छत्तीसगढ़ ओडिशा त्रिसन्धिस्थल समीपे मेरेडुमिल्ली वनेषु प्रातः शीर्षसेनापतिना माडवी हिडमया सह 6 माओवादिनः मारिताः। आन्ध्रप्रदेशस्य पुलिस महानिदेशकः हरीशकुमार गुप्तः अवदत् यत् समूहस्य सञ्चरणविषये विश्वसनीय सूचनाः प्राप्य संघट्टः अभवत्। सः इत्यपि अवदत् यत् अभियानकाले कोऽपि सुरक्षाकर्मचारी व्रणितः अपि न अभवदिति। ईडी इत्याख्यः प्रवर्तननिदेशालयः अद्य दिल्लीक्षेत्रे अल फलाह समूहेन सम्बद्धेषु 25तः अधिकेषु परिसरेषु अन्वेषणम् अकरोत्। अन्वेषणोपक्रमः रक्तदुर्गस्फोटेन सह वित्तीय अनियमितताभिः सम्बद्धमस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य केन्द्रीयमन्त्रिणः भूपेन्द्र यादवस्य लेखं समुल्लेखयन् बृहत्तरपारदर्शितया सामान्यमानकैश्च सह वैश्विक जलवायुचक्रस्य पुनर्निर्माणाय भारतीय अवसरान् अधोरेखितवान्। सामाजिक प्रसारमाध्यमे प्रधानमन्त्री अलिखत् यत् भारतस्य जलवायु वित्तवर्गीकरणस्य प्रारूपं तस्य वर्धमान देशीय हरितवित्तं च व्यावहारिक नेतृत्वस्य उदाहरणरूपेण कार्यं करोति। भविष्ये च अधिक प्रभावशाली वैश्विक संरचनायाः मार्गदर्शने साहाय्यं कर्तुं शक्नोति। तेनोक्तं यत् विकसितदेशाः जलवायु परिवर्तनमुद्दिश्य आधिक्येन सहयोगं कुर्युरिति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सम्मेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः आन्ध्रप्रदेशस्य तमिलनाडुराज्यस्य च यात्रायां भविष्यति। आन्ध्रप्रदेशस्य प्रवासे श्रीमोदी पुट्टापर्थी श्री सत्यसाई बाबा इत्यस्य महासमाधिं गत्वा प्रणामं करिष्यति।
तस्य सम्मानार्थं स्मारकमुद्रां मुद्रापत्राणां समुच्चयं च लोकार्पयिष्यति। कार्यक्रमावधौ प्रधानमन्त्री सभामपि सम्बोधयिष्यति। पश्चात् सः तमिलनाडुराज्यस्य कोयम्बत्तूरनगरं गत्वा दक्षिण भारत प्राकृतिक कृषि शिखर सम्मेलनम् इत्यस्य उद्घाटनं करिष्यति। कार्यक्रमावसरे श्रीमोदी पीएम किसान इत्यस्य 21तमं पुटकमपि वितरिष्यति। उत्तरप्रदेशस्य सोनभद्र जनपदस्य बिलही मारकुंडी इति कृष्णांगारतः अद्य पर्यन्तम् आहत्य 7 शवानि प्राप्तानि सन्ति। सर्वाणि मृतशरीराणि अभिज्ञातानि सन्ति। 6 शवाश्च दाहिताः। आकाशवाण्या सह वार्तालापं कुर्वन् मण्डलदण्डाधिकारी श्री BN सिंहः अवदत् यत् दुर्घटनायां पीडितानां परिवाराणि केन्द्रराज्यसर्वकारयोः साहाय्यं प्राप्स्यन्तीति। यद्यपि उद्धारणसंस्थाः उद्धारणकार्यस्य परिपूर्णं कृतवत्यः, तथापि स्थलस्य द्वितीयनिरीक्षणानन्तरमेव तत्समाप्तं घोषयिष्यते। बिहारराज्ये NDA पक्षस्य नवनिर्वाचितविधायकाः श्वः पटनानगरे मिलित्वा स्वनेतृत्वं निर्वाचयिष्यन्ति। भाजपा जनतादल संयुक्तः लोकजनशक्ति पार्टी रामविलास इति, हिन्दुस्तानी आवामी मोर्चा इति, राष्ट्रिय लोकमोर्चा इत्येतेषां 5 घटकदलानां 2200 NDA विधायकाः सभायां भागं ग्रहीष्यन्ति। मुख्यमन्त्री नीतीशकुमारः पुनः बिहारराज्ये NDA विधायकदलस्य नेतृत्वेन निर्वाचितः भवितुम् अर्हति। ततः NDA विधायकदलस्य नेता राज्ये नूतनं शासनं निर्मास्यति। अस्य वर्षस्य अन्ताराष्ट्रिय गीता महोत्सवस्य भागरूपेण भारतीय दूतावासेन अद्यतनविश्वे भगवद्गीतायाः प्रासंगिकता इति विषये चर्चासत्रस्य आयोजनं कृतम्। नेपालदेशस्य SBCC इत्यस्य छात्राः शिक्षकाश्च भगवद्गीतायाः विषयैः प्रेरिताः सांस्कृतिकनृत्यं सङ्गीतप्रदर्शनं च कृतवन्तः। उत्सवोऽयं सप्ताहपर्यन्ताय भवति। अस्मिन् वर्षे दिसम्बर मासस्य प्रथमदिनाङ्कतः गीता जयन्तीति दिवसादारप्स्यते। एतत् मुख्यतया हरियाणाराज्यस्य कुरुक्षेत्रे आचर्यते। भगवद्गीता भगवतः कृष्णेन कुरुक्षेत्रे अर्जुनाय प्रदत्तेति मन्यते। श्रीमद्भगवद्गीता प्राचीनकालादारभ्य हिन्दुधर्मावलम्बीनां दार्शनिक मार्गदर्शक आध्यात्मिक शिक्षाप्रदश्च ग्रन्थः अस्ति। संयुक्तराष्ट्रसङ्घस्य महासचिवः आन्तोनियो गुटेरसः बांग्लादेशस्य बहिष्कृतप्रधानमन्त्रिणः शेख हसीना इत्यस्याः मृत्युदण्डस्य विरोधम् अकरोत्। संयुक्तराष्ट्रसङ्घस्य प्रमुखस्य प्रवक्ता स्टीफन दुजारिक इत्येषः स्वस्य दैनिक वार्ताहर सम्मेलनावसरे अवदत् यत् संयुक्तराष्ट्रसङ्घः सर्वविधपरिस्थितिषु मृत्युदण्डप्रयोगं विरुध्य वर्तते इति। 78-वर्षीय राजनेत्रीं विरुध्य तस्याः अनुपस्थितौ ढाकानगरे देशस्य अन्ताराष्ट्रिय अपराध न्यायाधिकरणेन गतवर्षे छात्रनेतृत्वस्य विरोधप्रदर्शनावसरे कथित अपराधानां विषये विचारितः आसीत्। सा सम्प्रति निर्वासने निवसन्ती अस्ति। प्रवक्त्रा संयुक्तराष्ट्रसङ्घस्य मानवाधिकार उच्चायुक्तस्य वोल्कर टर्क इत्यस्य वक्तव्यम् उद्धृत्य उक्तं यत् केवलं बांग्लादेशस्य न्यायाधीशेन निर्मितेन स्थानीय न्यायालयेन मृत्युदण्डः दत्तः, यस्य नाम अन्ताराष्ट्रिय अपराध न्यायाधिकरणमिति आसीत्, येन सा मानवतां विरुध्य अपराधेषु दण्डिता अभवत्। एम्नेस्टी इंटरनेशनल इति संस्थया बांग्लादेशस्य प्राक्तन गृहमन्त्रिणा सह शेख हसीनां विरुध्य गतवर्षस्य छात्रनेतृत्वस्य विरोधेन सह सम्बद्धानां मानवताविरोधी अपराधान् अधिकृत्य तयोरनुपस्थितौ मृत्युदण्डेन दण्डननिर्णयस्य ह्यः निन्दां कृतम्। एम्नेस्टी इंटरनेशनल इत्यस्य महासचिवः अग्नेस काल मार्ड इत्यसः एकस्मिन् वक्तव्ये उक्तवान् यत् अयं निर्णयः न्यायस्य विफलतायाः प्रतिनिधित्वं करोतीति। भारतीय तटरक्षकदलं भारतीय जलक्षेत्रे अवैधतया मत्स्यपालनमुद्दिश्य 79 कर्मचारिभिः सह 3 बांग्लादेशी मत्स्यनौकायानानि अपि गृहीतवान् इति वार्ताः।